भवति ॐ स्वाहा स्वाहा सूर्याय ॐ ऋग्वेदाय नमः ॐ यजुर्वेदाय नमः ॐ सामवेदाय नमः अथर्ववेदाय नमः ॐ नमः सत्यानुगुणस्य प्राजापत्यस्य अनुष्ठानसन्नानि अग्निवायुः देवता नमः पितृभगवानि हवने वियोगः ॐ भूर्भुवः स्वाहा ॐ तन्नो अग्निः रणस्य विद्वान् दीपसेयो वयासयुक्ता स्वाहा इदं ॐ तन्नो अग्निः भवो भवति स्वाहा इदं ओम गणानां तांगंडगै हवामहे प्रियानंद्वां विपदि हवामहे विधिनां हवामहे।